ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। अच्सन्धिप्रकरणे अपि प्रकृतिभावः अस्माभिः पठ्यमानः वर्तते। अस्य अच्सन्धिप्रकरणस्य षष्टितमः पाठः गतपाठः प्रवृत्तः। तस्मिन् षष्टितमे पाठे वयं तत्र ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रम् आदाय विशिष्टं किञ्चन विचारं कृतवन्तः। तत्र सूत्रार्थः दृष्टः। ईदुदेदन्तं द्विवचनं प्रगृह्यं स्यात् इति। तर्हि तत्र क्रमशः उदाहरणानि साधितानि। हरि एतौ, विष्णु इमौ, गङ्गे अमौ, पचेते इमौ इत्यादीनि। तत्र नाम ईदुदेदात्मकं द्विवचनम् इति यदि सूत्रार्थः क्रियेत तर्हि का आपत्तिः इति अस्माभिः पठितम्। नाम ईदुदेदन्तम् इत्यनुक्त्वा यदि ईदुदेदात्मकं द्विवचनम् इति वदामः तर्हि पचेते इमौ इत्यत्र प्रगृह्यसंज्ञा न स्यात् इति अस्माभिः तत्र दृष्टम्। ततः परं तत्र प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणमिति परिभाषायाः प्रवृत्त्या ईदुदे द्विवचनान्तम् इति न स्वीक्रियते। कुतः? तस्याः परिभाषायाः निषेधात्। स च निषेधः प्रत्ययग्रहणे संज्ञाविधौ तदन्तग्रहणं नास्ति इति अपरया कयाचित् परिभाषया ज्ञाप्यते। तस्य फलं तु कुमार्योः अगारं कुमार्यगारम् इत्यत्र ओस् प्रत्ययस्य द्विवचनस्य ईदुदेदन्तत्व अभावात् तत्र प्रगृह्यसंज्ञा न भवति। अन्यथा कुमार्योः अगारम् इति समासे कुमारी अगारम् इति प्रत्ययलक्षणत्वं समाश्रित्य कुमारी अगारम् इति अनिष्टः प्रयोगः स्यात्। सः अयम् अनिष्टः प्रयोगः यथा न स्यात् तदर्थम् ईदुदे द्विवचनम् इत्येव तत्र व्याख्यायते, न तु तत्र ईदुदेदन्तं द्विवचनम् इत्येव व्याख्यायते, न तु ईदुदेदन्तं द्विवचनान्तम् इति व्याख्यायते इति तत्र कश्चन विशिष्टः विचारः अस्माभिः गते पाठे कृतः इति एतावत् पठित्वा तदनन्तरं तत्र महाभारतस्य एकस्मिन् प्रयोगे अस्माभिः विचारः क्रियमाणः अस्ति। महाभारतस्य श्लोकः मणीववोष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इति वर्तते। तस्य श्लोकस्य अत्र नाम तस्मिन् श्लोके अपि कविना यः प्रयोगः कृतः मणि इव, तत्र मणि इत्यस्य ईकारान्तत्वात् द्विवचनान्तत्वात् च प्रगृह्यसंज्ञा स्यात्, परन्तु सा इयं प्रगृह्यसंज्ञा अत्र न दृश्यते। अत्र तु सवर्णदीर्घः दृश्यते मणिव इति। तर्हि कथम् अस्य प्रयोगस्य तत्र साधुत्वं वक्तव्यम् इति प्रश्नः अस्माकं पुरतः आसीत् इति अयं विचारः अस्माभिः गतपाठे उपस्थापितः इति। एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठे व्याख्यायाः पङ्क्तिः नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्।
ननु मणिवोष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इति भारतश्लोके मणि इवेति ईकारस्य प्रगृह्यत्वे सति प्रकृतिभावः सवर्णदीर्घः न स्यात् इत्यत आह। अतः कथयति मूले मणि ओष्ट्रस्य इत्यादिना। एतावत्पर्यन्तं गते पाठे अस्माभिः विषयः स्पष्टः कृतः आसीत्। इदानीम् अस्य प्रकरणस्य अत्सन्धिप्रकरणस्यास्य एकषष्टितमस्य पाठस्य अथवा एकषष्टस्य पाठस्य आरम्भः भवति। समीचीनम्। एतेन व्याजेन भवतां सङ्ख्यायाः तत्र पूर्णार्थकप्रत्ययसहितायाः अभ्यासः अपि जायमानः अस्ति। यदि भवन्तः जानन्ति तर्हि तु क्लेशः एव नास्ति। प्रथमपाठादारभ्य तासां सङ्ख्यानां मया तत्र पूर्णार्थकप्रत्ययान्तत्वेन तत्र पाठः नामसङ्कीर्तनं तस्य तस्य पाठस्य क्रियते। यथा एकषष्टितमः इत्यपि भवति, एकषष्टः इत्यपि भवति। अत्र पूर्णार्थकः प्रत्ययः भवति तमट् अपि च डट्। तस्य विषये वयं तद्धितप्रकरणे पठिष्यामः। कः अर्थः अस्य पूर्णार्थकस्य इति चेत् इति संक्षेपेण अवगन्तुं भवन्तः अत्र एवमेव अवगच्छन्तु। एकषष्टितमः अर्थात् 61st इति। षष्टितमः नाम 60th इति यद्वदामः आङ्ग्लभाषायां, तथा विशेषेण तु स्पष्टता अग्रे भविष्यति। आम्, षष्टः न भवति। समीचीनं। यथा 50 भवति स्म, 40 भवति स्म, 30 भवति स्म, 20 भवति स्म, तद्वत् षष्टः न भवति। केवलं षष्टितमः एव भवति। पुनः इतः अग्रे एकषष्टितमः इत्यपि भवति, एकषष्टः इत्यपि भवति। पुनः सप्ततितमः इत्येव भवति, सप्ततः इति न भवति। अस्तु, अन्यथा अत्र भिन्नः एव पाठः आरब्धः भविष्यति। सद्यः वयम् अस्मात् विषयात् बहिः निर्गच्छामः। अग्रे अग्रे भवन्तः यदि तावतीं सङ्ख्यां यावत् वयं प्राप्स्यामः तत्र अवधानं करिष्यन्ति एव। विशेषेण तद्धितप्रकरणे विंशत्यादिभ्यस्तमडन्यदर्स्याम् इत्यादि सूत्रपठनवेलायां भवतां पूर्णतया स्पष्टता भविष्यत्येव। सम्यक् भवतु। एवं तर्हि तत्र प्रकृतमनुसरामः। कथं कवेः अयं प्रयोगः साधुत्वं भजेत। तर्हि तत्र उच्यते, मूले पश्यन्तु, मणि ओष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इत्यत्र तु इवार्थे वशब्दः वा शब्दो वा बोध्यः इति कथयति। नाम आदौ मूलस्य व्याख्यानं करोमि, सरलतया तस्य प्रतिपादनं करोमि, ततः व्याख्यायां किमुक्तम् इति द्रक्ष्यामः। किं कथयति नाम इति भारतश्लोके भोः मणि इव इति तत्र विग्रहः नास्ति। सम्यक्। अत्र सवर्णदीर्घप्रसङ्गः एव नास्ति। अत्र मणि इति द्विवचनान्तं वर्तते, मणि इति शब्दस्य पुल्लिङ्गस्थस्य। ततः अनन्तरं व इति शब्दः अस्ति अथवा वा इति शब्दः अस्ति, अव्ययरूपः। यदि व शब्दं स्वीकुर्मः तर्हि व उष्ट्रस्य, एतद् मेलनेन वोष्ट्रस्य इति गुणयुक्तं रूपं भवति। सम्यक्। यदि वा इति शब्दं स्वीकुर्मः तर्हि अपि वा उष्ट्रस्य, यथा गङ्गा उदकं गङ्गोदकम्, एवमेव अत्रापि गुणसन्धिः वा
उष्ट्रस्य वोष्ट्रस्य इति तत्र नाम रूपसिद्धिः भवति। नाम एवं रीत्या अत्र पदविभागः ज्ञातव्यः भवता, नाम पूर्वपक्षिणा भवता अत्र पदविभागः यः इत्थं शङ्कितः कथं मणि इव उष्ट्रस्य, तदनन्तरं भवान् यदि यत्र सवर्णदीर्घस्य तत्र अनिष्टतां प्रतिपादयति तर्हि तादृशं भवतः व्याख्यानम् अथवा तादृशः भवतः अयं विग्रहः पदविभागो वा नैव युज्यते, तत्र युक्तिः नास्ति। अत्र युक्तिः एवमस्ति, मणि इति द्विवचनान्तं पृथक्, तदनन्तरम् अग्रिमं पदं वर्तते अव्ययरूपं वा अथवा व। कस्मिन् अर्थे तदुभयम् उपयुज्यते इति चेत् कथयति मूले इवार्थे कथयति इत्यत्र तु इवार्थे वशब्दः वा शब्दः वा बोध्यः, अर्थात् वशब्दः अथवा वा इति शब्दः बोध्यः। नाम व इति एकम् अव्ययं वर्तते, सः इवार्थे तद् अव्ययम् अथवा सः शब्दः इवार्थे अपि प्रयुज्यते। एवमेव वा इति अन्यः कश्चन शब्दः वर्तते, सः अपि तत्र इव इत्यस्मिन् अर्थे उपयुज्यते। यद्यपि वा इति अथवा प्रश्नकरणादिषु अपि उपयुज्यते, परन्तु इव इति इत्यस्य अव्ययस्य यः उपमानोपमेययोः कश्चन सम्बन्धस्थापनाय इव इत्यस्य अव्ययस्य यः प्रयोगः अस्माभिः क्रियते, तत्र उपमानोपमेयत्वसम्बन्धस्फोरकस्य कस्यचित् तस्य अर्थे एव अयं वा अथवा अयं व इति शब्दः भवति। सः व अथवा वा अत्र अस्ति, सः इवार्थे भवति, अतः तस्य वा उष्ट्रस्य इत्यत्र गुणः क्रियते, ओष्ट्रस्य इति उच्यते। अतः अयं प्रयोगः तत्र असाधुप्रयोगः इति न भ्रमितव्यम् इति तत्र न शङ्कनीयम्, एतादृशी शङ्का तत्र न कर्तव्या। समीचीनं। तत्र अस्माभिः नाम प्रकारान्तरेण समन्वयनं कर्तव्यं। तर्हि एवं रीत्या यदि भवान् अत्र इवार्थे विद्यमानं व शब्दम् अथवा वा इति शब्दम् अव्ययरूपं गृहीष्यति तर्हि अत्र न च तत्र मणि इति द्विवचनान्तात् परतः ईदन्तात् परतः इव इत्यस्य इकारः लभ्यते, न च प्रकृतिभावात् सवर्णदीर्घाय काचित् समस्या अत्र भविष्यति। अतः अत्र न तु इव शब्दः वर्तते मणि इत्यस्मात् परतः, न च प्रकृतिभावविषये काचित् अनिष्टता वर्तते, न च सवर्णदीर्घादिकस्य एव अत्र प्रसङ्गः वर्तते। सम्यक्। कदाचित् सवर्णदीर्घानन्तरं मणिवोष्ट्रस्य एवं वक्तुं शक्येत, परन्तु सः तद् विधानं नास्ति संस्कृतभाषायां। तत् संस्कृतभाषायाः स्वरूपविरुद्धं, सन्धिनियमविरुद्धं। यतः ईकारान्तः द्विवचनस्थः यदि वर्तते अथवा ईकारान्तं यद्विवचनं वर्तते ततः परतः यदि तत्र अच् भवति तर्हि तस्य प्रगृह्यसंज्ञा तु भवत्येव, परन्तु प्रगृह्यत्वात् प्रकृतिभावः अपि भवति। अतः एवं रीत्या कवीनां हृदयम् अथवा कवीनां स्वारस्यं तत्र अस्माभिः अवगन्तव्यं भवति। कविः तु महान् कश्चन तत्र जनः भवति, कविः सामान्यः न भवति। अस्मादृशाः तु वयं तु
तत्र एकम् एकं शास्त्रं पठित्वा अस्तु अहं व्याकरणे गतिम् आवहामि, अहं वेदान्ते गतिम् आवहामि, अहं वेदे गतिम् आवहामि, अहं ज्योतिषिकः अस्मि इत्यादि इत्यादि वयं सर्वं चिन्तयामः। परन्तु कविः तु सर्वशास्त्रपण्डितः भवति। सः व्याकरणं जानाति, अलङ्कारं जानाति, इतिहासं जानाति, सर्वाणि शास्त्राणि तस्य विलसति, प्रकृतिज्ञानं, सृष्टिविज्ञानं, सर्वविधम् अपि ज्ञानं तस्य भवति। ततः परमेव सः अतीव रुचिरया शैल्या येन लोकः तत्र समनन्तरमेव मन्त्रमुग्ध इव लोकोत्तरस्य आनन्दस्य प्राप्तिं कुर्यात्। अतः अवश्यं तत्र कवीनां प्रयोगान् दृष्ट्वा आन्तम् अस्माभिः प्रयासः कर्तव्यः तस्य प्रयोगस्य साधनाय। किमुत तत्र महर्षिबादरायण वेदव्यासमहोदयः यत् तस्य अयं प्रयोगः असाधुः न सुतरां भवितुम् अर्हति। अतः तत्र प्रकारान्तरेण अस्माभिः शब्दचिन्तनम् अवश्यं कर्तव्यम्। एतेन अस्माकं पाठकानां कृते एकः अयम् अपि इतः पाठः लभ्यते, अथवा एकः सन्देशः अस्माकं कृते ग्रन्थकारेण प्रदत्तः अस्ति अत्र, यद्वयम् एकस्य शब्दस्य एकेन एव दृष्टिकोणेन अथवा एकया एव दृष्ट्या तस्य व्युत्पत्तिप्रकारं न चिन्तयेम। तत्र विभिन्नप्रकारैः व्युत्पत्ति मार्गान् अन्विष्यन्तः साधुत्वप्रकारम् अवश्यं चिन्तयेम। आन्तम् अस्माभिः साधुत्वप्रतिपादनाय यत्नः कर्तव्यः। अयं शब्दः असाधुः इति झटित्येव अस्माभिः साहसवद्भिः नैव कदापि भाव्यम्। समीचीनम्। एतादृशानि स्थलानि तत्र अनेकत्र ग्रन्थे अग्रे एतेन प्रदास्यन्ते। तस्मिन् प्रकरणे प्रकरणे उद्धरणपूर्वकं कविप्रयोगान् एषः ग्रन्थकारः प्रदास्यति। तेन च अस्माकमपि तत्र एतद्व्याजेन साहित्ये अपि काचित् गतिः भविष्यति। कवीनां प्रयोगाणां विशिष्टः कश्चन परिचयोऽपि भविष्यति। पुनः कथं शब्दानाम् अन्वाख्यानं व्याकरणदृष्ट्या प्रकारान्तरेणापि कर्तुं शक्यते इति कश्चन विवेकः लप्स्यते। तद्विवेके च उत्तरोत्तरं प्रौढत्वम् आयास्यति। कथयति व्याख्याता। वं प्रचेतसि जानीयाद् इवार्थे च तदव्ययम् इति मेदिनी। वम् इति प्रचेतसि जानीयात्, इवार्थे च प्रचेतसः अर्थे अपि च इवार्थे अपि वम् इत्यस्य व इत्यस्य प्रयोगः क्रियते इत्यर्थः। अग्रे कथयति। इति मेदिनीकोशे एवं वर्तते। वा यथा तथा एवं साम्ये इत्यमरः। नाम वा यथा तथा एवं साम्ये। नाम वा एते शब्दाः यथार्थे तथार्थे एवम् इत्यस्मिन् अर्थे साम्ये इत्यस्मिंश्च अर्थे प्रयुज्येते वा इति शब्दद्वयं। न एवं व्याख्यानं नास्ति। वा इति शब्दं यथा तथा अपि च एवम् एतावन्तः एते शब्दाः साम्यार्थे उपयुज्यन्ते इत्यर्थः। एवं रीत्या अमरकोशस्य अस्याः पङ्क्तेः व्याख्यानं कर्तव्यम्। अस्माभिः तु अस्याः पङ्क्तेः इदमेव ग्राह्यं यद् वा इति शब्दद्वयम् अव्ययरूपं यद्भवति तत् साम्यार्थे प्रयुज्यते। साम्यञ्च तत्र इव इति शब्देनापि द्योत्यते। उपमानोपमेययोः यत्र कश्चन विशिष्टः धर्मः विवक्षितः भवति समानः, तादृशसाम्यकथनाय इव शब्दः यथा उपयुज्यते अव्ययरूपः, तद्वद् व अपि च वा इत्यपि उपयुज्यते। सम्यक्। चन्द्र इव मुखम् एतद् वयम् एवमपि वक्तुं शक्नुमः। चन्द्रो वा मुखम् अथवा
चन्द्रो वमुखम् इत्यपि वयं तत्र वक्तुं शक्नुमः, प्रयोक्तुं शक्नुमः इति। एवं रीत्या अत्र विशिष्टः कश्चन प्रयोगः एतद्व्याजेन, नाम एतत् प्रयोगव्याजेन अस्माकं तत्र अस्मिन् प्रगृह्य संज्ञा सम्बद्धे प्रथमे सूत्रे इतोपि काचित् दार्ढ्यं लब्धं स्यादेव इति। एतावता प्रकृतिभावप्रकरणस्य प्रथमस्य सूत्रस्य अस्माभिः अत्र पठनं कृतं वर्तते। मित्राणि, इदानीं वयं प्रकृतिभावप्रकरणस्य अस्य अग्रिमं सूत्रं पठामः। अष्टाध्याय्यामपि साक्षात् तत् सूत्रम् अग्रिममेव भवति। तच्च इत्थम्। अदसोमात्। सम्यक्। अदसः इति षष्ठीविभक्तेः एकवचनान्तं भवति। मात्। मात् इत्यत्र पञ्चमी विभक्तिः वर्तते, एकवचनञ्च तस्य वर्तते। तत्र ईदूदेत् द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् ईदूदेत् इति अनुवर्तते। ईदूदेत् ईदूदेत् नैव, ईदूत् इत्येव अनुवर्तते। व्याख्याता कथयिष्यति। प्रगृह्यम् इत्यस्य च अनुवर्तनं भवति। सम्यक्। तर्हि तत्र व्याख्यातारम् अनुसरामः। किं कथयति पश्यन्तु। अदसोमात् कथयति अदस इत्यवयवषष्ठी इति। अदसः इत्यत्र अवयवषष्ठी वर्तते। नाम अदस इत्यस्य स्थानषष्ठी एषा नास्ति। नाम षष्ठीस्थाने योगा इति यत् सूत्रं तस्य सूत्रस्य अयं विषयः न इत्यर्थः। समीचीनम्। तर्हि अग्रे कथयति अदसशब्दावयवान्मकारात्। तत्र विभज्य पठामः यदि अदशब्दावयवात् मकारात् इत्यर्थः। कस्य? अदसोमात् इत्यस्य। नाम अदसशब्दस्य यः मकारः वर्तते तस्मात् मकारात् इति अर्थः अत्र लभ्यते। अग्रे कथयति ईदूदेत् इति प्रगृह्यम्। नाम ईदूदेत् इति प्रगृह्यम् इति च अनुवर्तते, एत् इति नानुवर्तते। एत् इति कुतः नानुवर्तते तदग्रे वक्ष्यते। अग्रे कथयति मादिति दिग्योगे पञ्चमी। मात् इति श्रूयते खलु उपरि। तद् म इति अकारान्तात् अकारान्तस्य म इत्यस्य पञ्चमी विभक्तेः एकवचनं वर्तते मात् इति। तत्र अकारः उच्चारणार्थः वर्तते। वस्तुतः मात् इत्यनेन व्यञ्जनमेव अपेक्षितं। नाम व्यञ्जनरूपः यः म इति वर्णः तस्मात् इति। स च म कस्य? अदसशब्दस्य। सम्यक्। अतः कथयति मात् इति अग्रे कथयति मात् इति दिग्योगे पञ्चमी इति। एवं खलु। दिग्योगपञ्चमी एषा वर्तते। अर्थात् तस्मादित्युत्तरस्य इत्यस्याः परिभाषायाः अयं विषयः भवति। कुतः? पञ्चमी अत्र श्रूयते। अतः कथयति परशब्दः अध्याहार्यः। नाम तस्मादित्युत्तरस्य इत्यनेन आगच्छति खलु। तत्र यदा अर्थं कुर्मः किं? पञ्चमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् इति खलु वयं पठामः।
अतः अत्रापि परस्य परशब्दः यः वर्तते तस्य अध्याहारः कर्तव्यः। सम्यक्। तदाह अस्मात् परौ इति सूत्रार्थं द्रक्ष्यामः, परन्तु ततः अपि पूर्वम् अदसः इत्यत्र का विभक्तिः उक्ता इति चेत् षष्ठी विभक्तिः उक्ता। परन्तु अदस् इति शब्दस्य किं षष्ठी विभक्तिः अदसः इति सम्भवति वा? तत्र पुल्लिङ्गे अदसशब्दस्य षष्ठीविभक्तेः एकवचने किं रूपं भवति? अमुष्य। स्त्रीलिङ्गे अमुष्याः, नपुंसकलिङ्गे अमुष्य इत्येव। अत्र उच्यते भवद्भिः, नाम भवन्तः चिन्तयेयुः यत् अत्र भवद्भिः उच्यते अदसः इत्यत्र षष्ठीविभक्तिः अस्ति। तन्न अवगम्यते कथम् अत्र षष्ठीविभक्तिः अस्ति अदसः इति चेत् सत्यं, शङ्का समीचीना वर्तते। भवन्तः इको गुणवृद्धिः इति स्मरेयुः। तत्र इकः इति प्रथमान्तं षष्ठ्यन्तस्य अनुकरणं कृतम् आसीत्, एवं खलु? प्रकृतिवदनुकरणं भवति इति कश्चन न्यायः तत्र सामान्येन मया उक्तः, सः प्राधान्येन तत्र बोधितः इति तु न, सामान्येन तत्र तन्न्यायमादाय काचिद् स्पष्टता मया तत्र कृता, अथवा स्पष्टतां कर्तुं यत्तं। तादृशः एव विचारः अत्रापि अस्ति, अवधानेन शृण्वन्तु, सरलैः वचोभिः कथयामि। पश्यन्तु, अत्र अदस् इति यः शब्दः वर्तते किल, मूलशब्दः, तस्य मूलशब्दस्य या प्रकृतिः, का प्रकृतिः? अदस् इत्येव खलु प्रकृतिः। अतः तस्याः प्रकृतेः अत्र अनुकरणमात्रं विधाय, नाम केवलायाः प्रकृतेः एव तत्र हलन्तशब्दवत् रूपाणि चालितानि वर्तन्ते। यथा जगत्शब्दः, जगत्, जगति, जगन्ति, तस्य षष्ठीविभक्तेः एकवचने किं भवति? जगतः। एवमेव अत्र अदस् इति शब्दः वर्तते सकारान्तः, तस्य षष्ठीविभक्तेः द्विवचने रूपं भवति अदसः। एकवचने किं रूपं भवति? अदसः इति रूपं भवति। अतः नाम तस्य शब्दस्य, अदसशब्दस्य या मूलप्रकृतिः वर्तते, अर्थात् मूलशब्दः यः वर्तते, तस्य शब्दस्य अनुकरणमात्रं विधाय शास्त्रप्रक्रियायाः निर्वाहार्थं तस्य शब्दस्य अनुकरणात्मकतया अथवा अनुकरणेन निर्देशमात्रं क्रियते। केवलस्य निर्देशस्य एव तत्र निर्देशं कर्तुमेव तस्य सा प्रकृतिः तत्र आश्रीयते। यद्यपि वयं जानीमः अदसशब्दस्य पुल्लिङ्गे अमुष्यः इति रूपम्, अमुष्य इति रूपं, स्त्रीलिङ्गे अमुष्याः, नपुंसकलिङ्गे अमुष्य इत्येव। परन्तु तत्र प्रकृते तु सूत्रे तथा नास्ति, प्रकृते अमुष्योमात् इति नास्ति, परन्तु अदसोमात् इति अस्ति। यतः प्रकृते अदस् शब्दस्य, अदसशब्दः अत्र विवक्षितः वर्तते, तस्य अदसशब्दस्य यानि रूपाणि वर्तन्ते तानि रूपाणि अत्र विवक्षितानि वर्तन्ते। तानि च रूपाणि आदाय वयम् इदानीम् अचिरेण तत्र अग्रे सिद्धतां, नाम अग्रिमं विषयं ज्ञास्यामः, पठिष्यामः। तत्र सूत्रार्थं पश्यन्तु किमुच्यते? अस्मात् परौ ईदूतौ प्रगृह्यौ स्तः इति उच्यते। एवं खलु? अस्मात् परौ, कस्मात् परौ नाम ईकारात् ऊकारात् च परौ, नैव क्षन्तव्यः, अस्मात् परौ नाम अदसशब्दस्य यः मकारः वर्तते तस्मात्
परौ कौ ईकारः ऊकारश्च प्रगृह्यौ स्तः। अदसशब्दस्य यः मकारः वर्तते तस्मात् मकारात् परतः यदि ईकारः वर्तते अथवा ऊकारः वर्तते तर्हि तस्य का संज्ञा भवति? प्रगृह्यसंज्ञा भवति इति। समीचीनम्। इदानीम् अस्माभिः एतद् द्रष्टव्यं वर्तते यत् अदसशब्दस्य अदस् इति यः शब्दः वर्तते तस्मिन् मकारः तु न दृश्यते खलु। तत्र तु अदस् अदस् इत्येव दृश्यमानं वर्तते, एवं वा न वा? तर्हि तत्रुच्यते भोः मूलप्रकृतेः विषये न उच्यमानं वर्तते, अत्र निष्पन्नं यत् पदं वर्तते। समीचीनं। तत्र निष्पन्ने अदसशब्दात् निष्पन्ने पदे यदि मकारात् परतः ईकारः अथवा ऊकारः दृश्यमानः वर्तते तर्हि तस्य प्रगृह्यसंज्ञा वक्तव्या इति। तर्हि अदसशब्दे क्व मकारात् परतः ईकारः अथवा ऊकारः लभ्यते इति यदि द्रष्टव्यं तर्हि अस्माभिः एकवारम् अदस् शब्दस्य त्रिषु लिङ्गेषु यानि रूपाणि भवन्ति तेषाम् एकवारं तु अवश्यं दर्शनम् अथवा तत्र पठनं तु नितान्तमेव कर्तव्यं। ततः परमेव इदानीम् अग्रे सूत्रार्थस्य स्पष्टता अत्र भविष्यति। अतः सर्वादौ वयम् अदसशब्दस्य पुल्लिङ्गस्थानि रूपाणि एकवारं पश्यामः। तदर्थं भवन्तः टिप्पणीपुस्तिकायां लेखितुमपि शक्नुवन्ति अथवा भवतां दूरवाण्यां किमपि ऐप् अस्ति तदपि द्रष्टुं शक्नुवन्ति अथवा मामेव श्रुत्वा भवद्भिः शब्दस्य रूपाणि तत्र बुद्धौ स्थापनीयानि अथवा रूपचन्द्रिका काचित् अस्ति भवतां सविधे तद् उद्घाट्य पश्यन्तु। तत्र पुल्लिङ्गे प्रथमाविभक्तिः असौ अमू अमी। पश्यन्तु, प्रथमायां विभक्तौ मकारः श्रुतः वा क्वचित्? आम्, द्विवचने श्रुतः। तस्मात् परः ऊ अस्ति? आम्, अस्ति। एवमेव बहुवचने अपि तत्र अमी इति पदे मकारः श्रूयते, तस्मात् परतः इ अस्ति? आम्, अस्ति। इदमेव कथयन्नस्ति एतत् सूत्रं। पश्यन्तु किम्? अस्मात् परौ। व्याख्याता कथयति अदशब्दावयवा मकारात् परौ। नाम अदसशब्दस्य यानि रूपाणि सन्ति तेषु रूपेषु यः मकारः अस्ति तस्मात् परतः यः ईकारः अथवा ऊकारः तयोः प्रगृह्यसंज्ञा भवति। समीचीनम्। द्वितीयां विभक्तिं पश्यन्तु अदसशब्दस्य। अमुम् अमू अमून्। सम्यक्। अमुम् इत्यत्र तु ह्रस्वः उकारः वर्तते, तदपि मध्ये। अमू इत्यत्र मकारात् परतः दीर्घः ऊकारः वर्तते। अमून् इत्यत्रापि मकारात् परतः दीर्घः ऊकारः वर्तते। सम्यक्। इदानीम् अग्रिमाणि अपि रूपाणि पश्यन्तु। तृतीया अस्ति अमुना अमूभ्याम् अमीभिः। अस्यां विभक्तौ अपि क्वचित् मकारात् परतः उकारः वर्तते, क्वचित् मकारात् परतः ऊकारः वर्तते, क्वचित् मकारात् परतः ईकारः वर्तते। सम्यक्। ततः अमुष्मै अमूभ्याम् अमीभ्यः। पञ्चमी अमुष्मात् अमूभ्याम् अमीभ्यः। षष्ठी अमुष्य अमुयोः अमीषां। सप्तमी अमुष्मिन् अमुयोः अमीषु इति। समीचीनम्। सर्वस्यामपि विभक्तौ वयं तत्र मकारात् परतः ईकारम् ऊकारं वा पश्यन्तः स्मः एव। क्वचित् ह्रस्वः उकारः वर्तते, क्वचित् दीर्घः ऊकारः अस्ति।
परन्तु विशिष्य अस्माकं विचारः अथवा प्रगृह्यसंज्ञायाः यत् फलं वर्तते तत् फलं तत्रैव अस्ति, अथवा प्रगृह्यसंज्ञायाः प्रयोजनं तत्रैव अस्ति यत्र अयम् ऊकारः अथवा ईकारः पदस्य अन्ते वर्तते। यतः प्रगृह्यसंज्ञा किमर्थं? प्रकृतिभावार्थं। प्रकृतिभावश्च केन भविष्यति? प्लुतप्रगृह्या अचिनित्यम् इत्यनेन भविष्यति। तर्हि प्लुतप्रगृह्या अचिनित्यम् इत्यनेन प्रकृतिभावः यदि वक्तव्यः तर्हि तत्र परतः अच् खलु अपेक्षितः। सम्यक्। तर्हि परतः अच् तदा एव लप्स्यते यदि अदसशब्दस्य मकारात् परतः यः ऊकारः अथवा ईकारः यदि तस्य पदस्य अन्ते भवति, नान्यथा। उदाहरणाय प्रथमा द्विवचनम् अमू, प्रथमा बहुवचनम् अमी, अथवा द्वितीया द्विवचनम् अमू। अत्र ऊकारः ईकारो वा पदस्य अन्ते वर्तते। सम्यक्। अन्यत्रापि दीर्घः ऊकारः वर्तते, यथा अमूभ्यां। तस्य प्रगृह्यसंज्ञा प्राप्नोति केन? अदसोमात्। यतः अदसशब्दस्य मकारात् परतः एषः ऊकारः वर्तते। परन्तु सत्यामपि प्रगृह्यसंज्ञायां प्रयोजनं किमपि नास्ति। कुतः? यतः प्रगृह्यभावस्तु तस्य सः ऊकारः न प्रकृतिभावस्तु तत्र कदापि न भविष्यति। कुतः? यतः तस्मात् ऊकारात् परतः भ्याम् इत्यस्य भकारः वर्तते। कदापि तस्मात् परतः अच् लब्धुं नैव शक्यते। एवमेव अमीभिः। अमीभिः इत्यत्रापि मकारात् परतः ईकारः अस्ति, परन्तु प्रगृह्यसंज्ञा अपि प्राप्नोति, परन्तु प्राप्नोति किं? भवत्येव, परन्तु प्रगृह्यसंज्ञायाः प्रयोजनं किमपि नास्ति। यतः कदापि ततः परतः अच् प्राप्तुं न शक्यते, येन अत्र प्रगृह्यभावः प्रकृतिभावः स्यात्। अतः अधशब्दस्य रूपेषु तत्रैव अस्माकं प्रयोजनं वर्तते, यत्र मकारात् परतः ईकारः पदस्य अन्ते भवति, अथवा मकारात् परतः ऊकारः पदस्य अन्ते भवति। समीचीनम्। अपि च पुल्लिङ्गे एव अत्र उदाहरणानि भवन्ति, स्त्रीलिङ्गे न भवन्ति। स्त्रीलिङ्गे उदाहरणानि कुतः न भवन्ति इति अग्रे विषयः स्पष्टः भविष्यति। तथापि स्त्रीलिङ्गे विद्यमानानाम् उदाहरणानामपि अस्माकं परिचयः स्यात् अदस् शब्दस्य, नाम कथं रूपाणि भवन्ति। अतः एकवारं भवन्तः ध्यानेन शृण्वन्तु। वरं तु इदं भविष्यति यदि अस्य सूत्रस्य अवगमनात् पूर्वं भवतां पुरतः अथवा बुद्धौ अदस् शब्दस्य त्रिषु अपि लिङ्गेषु विद्यमानानि रूपाणि उपस्थितानि भवेयुः। यदि बुद्धौ न सन्ति तर्हि पुरतः विलिख्य स्थापयन्तु। यदि बुद्धौ सन्ति तर्हि पुरतः लेखनस्य प्रयोजनमेव तत्र नास्ति। अतः स्त्रीलिङ्गस्य उदाहरणानि अपि भवद्भिः श्रोतव्यानि। असौ अमू अमूः इति प्रथमा। अवधानं कुर्वन्तः भवन्तु। कुत्र ऊकारः ईकारो वा मकारात् परतः अन्ते श्रूयमाणः वर्तते पदस्य। द्वितीया एवं भवति अमुम् अमू अमूः इति। तृतीया अमुया अमूभ्याम् अमूभिः एवं। चतुर्थी अमुष्यै अमूभ्याम् अमूभ्यः। पञ्चमी अमुष्याः अमूभ्याम् अमूभ्यः। षष्ठी अमुष्याः अमुयोः अमूषाम्। सप्तमी अमुष्याम् अमुयोः अमूषु। समीचीनम्। अत्र वयं प्रथमा द्विवचनं द्वितीया द्विवचनं च पश्यन्तः स्मः, यत्र मकारात् परतः ऊकारः अस्ति पदस्य च अन्ते वर्तते इति एकम्।
समीचीनम्। इदानीं नपुंसकलिङ्गस्यापि पुरतः रूपाणि स्थापयन्तु। किमर्थम् एतत् पुनः पुनः वदन् अस्मि यत् सिद्धान्तस्य अवगमनसमये एतत् नितान्तमपेक्षितं। यदि अदसशब्दस्य रूपाणि एव अस्माकं स्पष्टानि न सन्ति तर्हि तत्र सिद्धान्तस्य अवगमने महान् कश्चन क्लेशः भविष्यति। अतः कथं कस्यां विभक्तौ कानि रूपाणि कथं वर्तन्ते इति परिज्ञानम् अस्माकं नितान्तम् अपेक्षितं भवति। अतः नपुंसकलिङ्गे अपि अवधानं कुर्वन्तु। क्व मकारात् परतः पदस्य अन्ते ऊकारः वा ईकारः वा श्रूयमाणः वर्तते। तत्र रूपाणि एवम्: अदः अमूनि प्रथमा, अदः अमूनि इति द्वितीया, अमुना अमूभ्याम् अमीभिः इति तृतीया, अमुष्मै अमूभ्याम् अमीभ्यः इति चतुर्थी, अमुष्मात् अमूभ्याम् अमीभ्यः इति पञ्चमी, अमुष्य अमुयोः अमीषाम् इति षष्ठी, अमुष्मिन् अमुयोः अमीषु इति सप्तमी। सम्यक्। एवं रीत्या अत्र अपि वयं पश्यन्तः स्मः यत् अधःशब्दस्य प्रथमाविभक्तेः द्विवचने, द्वितीयाविभक्तेः च द्विवचने मकारात् परतः ऊकारः श्रूयते। अन्यत्र तु नास्ति। न च मकारात् परतः ईकारः, दीर्घः ईकारः पदस्य अन्ते वा मध्ये वा क्वचित् अस्ति, तत्र श्रूयमाणः। समीचीनम्। एवञ्च एतावता वयं तत्र अदस् इति शब्दस्य रूपाणि त्रिषु अपि लिङ्गेषु दृष्टवन्तः। अस्माकं पुरतः अथवा अस्माकं मनसि इमानि रूपाणि सन्ति। सम्यक्तया अस्माकं परिचयः वर्तते यत् कस्मिन् लिङ्गे कस्य लिङ्गस्य अदस् शब्दस्य उदाहरणेषु मकारात् परतः ईकारः, ऊकारः, ईकारः च वर्तते पदस्य अन्ते। सम्यक्। इदानीं तत्र व्याख्यायाः क्रमम् अनुसरामः। व्याख्योन्मुखाः भवामः। किं कथयति? अदश्शब्दावयवमकारात् परौ। सूत्रार्थम् एकवारं पुनः पश्यामः। अस्मात् परौ। अस्मात् कस्मात्? मात्। मात् अर्थात् म इति व्यञ्जनात् इति। अस्मात् मकारात् परौ यौ ईदूतौ। यः ईकारः अथवा ऊकारः, कस्य च अयं मकारः? अदस् शब्दस्य मकारः इत्यत्र अवधानं कर्तव्यम्। प्रगृह्यौ स्तः नाम प्रगृह्य संज्ञकौ भवतः इति तत्र उच्यते। उदाहरणं पश्यामः। आदौ व्याख्याता किं कथयति तत् पश्यामः। एदिति नानुवर्तते नाम ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् तत्र ईदूदेत् इति पदात् अस्माभिः ईदूत् अनयोः एव अनुवर्तनं स्वीकृतं। तत्र ईदूदेद् इति समग्रमपि एकं पदं भवति। समाहारद्वन्द्वस्थं तत्पदं भवति इति वयं जानीमः। तस्मात् पदात् ईदूत् केवलम् इदमेव अस्माभिः स्वीक्रियते। क्वचिदेकदेशोऽप्यनुवर्तते नाम समग्रस्य पदस्य समग्रं पदं क्वचित् नापि अनुवर्तते। तस्मिन् समग्रे पदे कश्चन तस्य एकः भागः, कश्चन एकः देशः अपि अनुवृत्तितया लभ्यते। अत्र एवं तु न शङ्कनीयं यत् समग्रमेव पदम् अनुवृत्त्या लभ्येत, तत्र तस्य एकदेशः
कश्चन देशः एव अत्र अनुवृत्त्या कथम् आगन्तुं शक्नोति? यदि ईदूत् इति आगतं तर्हि एत् इति अपि कुतः नागच्छेत्? अतः तस्य अनुवृत्तेः बाधः अपि कुतः स्यात्? समग्रमेव पदं कुतो वा न अत्र अनुवर्तेत? तर्हि तथा नास्ति, तत्र एका परिभाषा एव वर्तते, नियमविशेष एव वर्तते, क्वचिदेकदेशोऽपि अनुवर्तते इति उच्यते। अग्रे पठिष्यते, कदाचित् आगमिष्यति, क्वचित् तर्हि स्फुटः सः विषयः अपि भविष्यति। परिभाषा काचित् वर्तते। एवं तर्हि किं कथयति व्याख्याता? एदिति नानुवर्तते, नाम ईत् एत् अनयोः एव अनुवर्तनं भवति, परन्तु किमर्थं नानुवर्तते? कारणं तत्र किं? तत् कथयति। किम्? अदश्शब्दे मकारात् परस्य एकारस्य असम्भवात् इति। नाम अदस् इति यः शब्दः वर्तते, तस्य यानि अपि रूपाणि अस्माभिः त्रिषु लिङ्गेषु पठितानि भवतां पुरतः सन्ति एव, अथवा भवतां बुद्धौ सन्ति एव, तत्र क्वापि मकारात् परतः एकारः न दृश्यते। एवं खलु? मकारात् परतः, यथा मकारात् परतः ईकारः दृष्टः अस्माभिः क्वचित्, मकारात् परतः ऊकारः अस्माभिः दृष्टः क्वचित्, तथा एकारः न दृश्यते। अतः अदसशब्दस्य यानि रूपाणि वर्तन्ते तेषु रूपेषु मकारात् परतः एकारस्य असम्भवः वर्तते। नाम सः तत्र कदापि भवितुमेव नार्हति, तादृशी प्रक्रिया एव नास्ति, अथवा तादृशं किमपि रूपम् एव न भवति अदसशब्दस्य यत्र मकारात् परतः एकारः भवति इति। सम्यक्। अग्रे द्विवचनम् इत्यपि नानुवर्तते। द्विवचनम् इत्यस्यापि अनुवर्तनं न भवति। कुतः कथयति? तत्रापि कारणम् अस्ति। अदश्शब्दे मकारात् परस्य ईकारस्य अमी इति बहुवचनत्वात् ऊकारस्य च मकारात् परस्य तत्र द्विवचनान्तेषु एव सत्त्वेन व्यावर्त्याभावात् इति। तत्र कारणद्वयं कथयति। नाम द्विवचनमिति किमर्थं न अनुवर्तते इत्यस्मिन् कारणं तत्र उच्यते। नाम एकं तु अदस् शब्दे मकारात् परस्य ईकारस्य अमी इति पश्यन्तु, अमी इत्यत्र बहुवचनम् अस्ति, एकवचनं तु नास्ति। यथा हरिः हरी हरयः, यथा हरी एतौ अस्माभिः साधितं, तद्वत् अत्र अमी इति द्विवचने नास्ति, अमी इति बहुवचनम् अस्ति। तत्र मकारात् परतः ईकारः दृश्यते। एवं खलु? अतः अमी इति बहुवचनात् ऊकारस्य च मकारात् परस्य, नाम ऊकारः यः वर्तते सः मकारात् परः भवति। मकारात् परस्य तत्र द्विवचनान्तेष्वेव सत्त्वेन व्यावर्त्याभावात्, नाम सः ऊकारः, दीर्घः ऊकारः यः वर्तते, सः दीर्घः ऊकारः द्विवचनान्तेषु एव श्रूयते इति नास्ति खलु? सः तु बहुवचने अपि श्रूयते, वा न वा? अमोभ्यः इति अपि रूपं दृष्टुं क्वचित् स्त्रीलिङ्गे तत्र बहुवचने अपि अस्ति ऊकारः। अमूः बहुवचने अपि अस्ति। अमून् इति बहुवचने अपि सः दीर्घः ऊकारः वर्तते। यदि द्विवचने एव अयम् ऊकारः भवति स्म, तर्हि तु अन्येषां तत्र व्यावर्तनम् अथवा निवृत्तिः तत्र भवितुम् अर्हति स्म। परन्तु तत्र पङ्क्तेः आशयः, नाम एकं प्रयोजनं तु अवगतं खलु? नाम बहुवचने अपि मकारात् परतः ईकारः श्रूयते, अतः अत्र द्विवचनम् इत्यस्य अनुवर्तनं कर्तुं न शक्यते। यतः सूत्रेण उच्यते मकारात् परतः यः ईकारः ऊकारश्च,
यदि द्विवचनस्य अनुवर्तनं स्वीकृतं तर्हि तु तत्र द्विवचने सति द्विवचने कदापि मकारात् परतः ईकारः न दृश्यते एव। पश्यन्तु, भवतां पुरतः एव रूपाणि सन्ति। मकारात् परतः ईकारः द्विवचने कदापि न श्रूयेत एव। तर्हि अत्र अस्मात् परतः ईदूतौ इति वचनं व्यर्थं स्यात्। अतः तदेव अत्र नाम मातग्रहणेन एव वस्तुतः अत्र ज्ञाप्यते यत् नैव नाम तत्र एतां व्यवस्थां दृष्ट्वैव वयं जानीमः यत् मकारात् परतः ईकारः कदापि तत्र अदसशब्दस्य रूपेषु द्विवचने न भवति। अतः गतसूत्रात् द्विवचनम् इत्यस्य अत्र अनुवर्तनं न भवति इति। अपरं कारणं किमुक्तम्? उकारस्य च मकारान्तात् परस्य द्विवचनान्तेष्वेव सत्त्वेन खलु व्यावर्त्याभावात्। नाम तत्र द्विवचनान्तेषु एव नाम द्विवचनान्तानि यानि पदानि सन्ति तेषु एव तत्र एषः ऊकारः भवति इति नास्ति खलु। परन्तु एषः किं कथयन् तत्र द्विवचनान्तेष्वेव सत्त्वेन नाम द्विवचनान्तेषु एव सः दीर्घः ऊकारः श्रूयते। अतः व्यावर्त्याभावात् नाम व्यावर्त्यत्वस्य अभावः भवति। व्यावर्त्यत्वं नाम अपाकरणत्वम् इति। नाम यदि एषः ऊकारः मकारात् परतः ऊकारः यदि नाम आशयः अत्र एषः मकारात् परतः ऊकारः यदि केवलः द्विवचने एव श्रूयते स्म, एवं खलु, अन्येषु वचनेषु यदि न श्रूयते स्म तर्हि तु वक्तुं शक्नुमः स्म यत् गतसूत्रात् अत्र द्विवचनम् इत्यस्यापि अनुवर्तनं भवतु। परन्तु तथा नास्ति। अन्येषु वचनेषु अपि ऊकारः श्रूयते मकारात् परतः। द्वितीयाविभक्तेः बहुवचनमेव पश्यन्तु, अमून्, तत्र मकारात् परतः ऊकारः वर्तते। अतः तादृशी अपि स्थितिः नास्ति येन अत्र वयम् इदम् उक्त्वा यत् द्विवचने एव ऊकारः श्रूयते अतः उत्वविषये वा तत्र द्विवचनस्य अनुवर्तनं भवतु, तथापि नास्ति। अतः बहुवचने अपि मकारात् परतः ऊकारः श्रूयते। तस्मात् किं? तस्मादिदं यत् प्रकृते एतत् कारणद्वयं पुरस्कृत्य नाम अमी अमून् इति बहुवचनस्थेषु रूपेषु मकारात् परतः ईकारम् ऊकारञ्च दृष्ट्वा वयम् इत्थं निर्णीमः यत् गतसूत्रात् एतत् सूत्रं प्रति तत्र द्विवचनम् इत्यस्य अनुवर्तनं न भवति इत्यपि कश्चन विशेषः आदौ एव यः ज्ञातव्यः सः व्याख्यात्रा उक्तः एव। समीचीनम्। इदानीं वयम् उदाहरणे प्रविशामः। उदाहरणमस्ति अमी ईशा इति। मूले पश्यन्तु, अमी ईशा। तत्र वयं पश्यन्तः स्मः अमी इत्यत्र मकारात् परतः ईकारः वर्तते। अतः अदसोमात् एतेन सूत्रेण तस्य प्रगृह्यसंज्ञा भवति। सम्यक्। परतः अच् यदि लभ्यते, अस्ति एव, ईशाः इत्यस्य पदस्य ईकारः अच् रूपः अस्ति एव। अतः पृथुप्रगृह्याः अचिनित्यम् इत्यनेन अत्र नित्यतया प्रगृह्यसंज्ञा भवति। अत्र सवर्णदीर्घः नैव प्रवर्तते, अन्यथा अमीषाः इति अनिष्टः प्रयोगः सन्धियुक्तः भवति स्म। तन्मा भूत् इति एतदर्थम् अत्र प्रकृतिभावः एव युक्तः। सम्यक्। इदानीम् अमी ईशा इत्यत्र मूले तु शब्दः कः अस्ति? अदस्। तत्र मकारः कथं लब्धः इति
स्पष्टतां कुर्वन् व्याख्याता शब्दाधिकारे पठिष्यमाणां प्रक्रियां किञ्चिदत्र लाघवेन दर्शयन् अस्ति। नाम कथम् अत्र मकारः लब्धः भवति, मकाराच्च परतः कथम् ईकारः लब्धः भवति, तदर्थं भवतां हस्ते टिप्पणीपुस्तिका अथवा लेखनी अस्ति एव, विलिख्य वयं स्पष्टतां करिष्यामः अथवा बुद्धौ वा स्थापयामः। पश्यन्तु किं लिखति। अदशब्दात् जसि त्यदाद्यत्वम्, अर्थात् अदस् इति लिखन्तु। अदस् इति सकारान्तः शब्दः, ततः परतः प्रत्ययः कः, जस् इति प्रत्ययः। समीचीनम्। तस्य अस् इति अवशिष्यते। समीचीनम्। अथवा जस् इत्येव भवतु सद्यः। आम्, कथयति त्यदाद्यत्वम्, अर्थात् एकं सूत्रं वर्तते, त्यदादीनामः। अतः अदस् जस् इत्यवस्थायाम् अदस् इत्यत्र सकारः अस्ति खलु। भवन्तः अग्रिमां प्रक्रियां कथयामि इत्यतः पूर्वम् इतोपि निर्देशम् अत्र दातुम् इच्छामि। भवन्तः एतां प्रक्रियां जागरूकतया लिखन्तु, अवगच्छन्तु च। कुतः? यतः अग्रे व्याख्यायां तादृशाः विचाराः आगमिष्यन्ति यत्र एषां प्रक्रियां नाम एतां प्रक्रियां यदि वयं न जानीमः तर्हि व्याख्यागताः विचाराः पूर्णतया स्पष्टतां न यास्यन्ति। अतः भवन्तः लिखन्तु अवश्यम् एतां प्रक्रियाम्। आम्, तर्हि त्यदादीनामः एतेन सूत्रेण अदस् शब्दे यः सकारः वर्तते अन्त्यः, तस्य स्थाने अकारः भवति। का स्थितिः जायते? अद अ जस्, अग्रे कथयति पररूपम्, अर्थात् अद इत्यत्र दकारात् परतः यः अकारः वर्तते, सकारस्य स्थाने च आगतः यः अकारः, तस्य स्थाने तयोः उभयोः स्थाने पररूपं भवति। नाम द्वयोः अकारयोः स्थाने परस्य यद्रूपं भवति तदेव भवति। परस्य रूपं किं? परः कः? तत्र अ इत्येव भवति। अतः आहत्य अद इत्येव लभ्यते। अद जस्। तदनन्तरं कथयति जसषि, नाम जसः स्थाने शी आदेशः भवति। एतदपि सूत्रं शब्दाधिकारप्रकरणे पठिष्यते। का स्थितिः जाता? अद इ, ततः कथयति आद्गुणः, गुणः भवति। का स्थितिः जाता? अदे, तदेव कथयति अग्रे। अदे इति स्थिते एकारस्य एत ईद् इति ईत्वम् एकं सूत्रं पठिष्यते। एत ईद्, ईद् अर्थात् ए, ईद् अर्थात् ई इति। सम्यक्। नाम एतः ईद् नाम एकारस्य स्थाने ई इति आदेशः भवति इति अर्थः। अतः अदे इत्यत्र ए अस्ति खलु, तस्य स्थाने ई इति जातः। का स्थितिः जाता? अदी इति लब्धं खलु। तदनन्तरं कथयति दस्यमत्वम्, एकं सूत्रं परिभाषाप्रकरणे किञ्चित् स्मृतम् आसीत्। तत्र प्रमाणकृतसाम्यपठनवेलायां, प्रमाणकृत आन्तर्यपठनवेलायाम् अदसोसेर्दादुदोमः अपेक्षितं चेत् रिक्तकाले तत् सूत्रं पश्यन्तु, तस्य अर्थं सामान्येन विचारयन्तु। अन्यथा विशेषेण तु वयं शब्दाधिकारप्रकरणे तत् पठिष्यामः एव। अतः दकारस्य मत्वं तत्र विधीयते। नाम अदी इति लब्धमासीत् खलु, दकारस्य स्थाने मकारः कृतः। अमी, कथयति अमी इति रूपं, नाम अमी इति रूपम् एवं रीत्या सिद्धं भवति इत्यर्थः। सम्यक्। अग्रे कथयति अत्र नाम कुत्र? अमी ईशा इत्यत्र, अथवा अमी इत्यत्र ईकारस्य द्विवचनत्वाभावात्, नाम एषः ईकारः यः वर्तते सः द्विवचनस्थः न वर्तते, अथवा द्विवचनाल्लब्धः न वर्तते। अतः द्विवचनत्वाभावात् पूर्वसूत्रेण प्रगृह्यसंज्ञा न प्राप्ता। नाम ईदुदे द्विवचनं प्रगृह्यं, तेन प्रगृह्यसंज्ञा प्राप्ता न भवति इत्यनेन सा विधीयते। अतः इत्यनेन नाम केन? पठिष्यमाणेन सूत्रेण। पठिष्यमाणं सूत्रं किम्?
नैव पठ्यमानेन सूत्रेण पठ्यमानं सूत्रं किम् अदसोमात् एतेन सह संज्ञा विधीयते समीचीनम् अतः अन्यत् कार्यं मया उक्तमेव ईशा इत्यस्य ईकारः परतः अस्ति अतः प्रगृह्यसंज्ञा अपि अस्य सम्पन्ना प्लुतप्रगृह्या अचिनित्यम् इत्यनेन प्रकृतिभावः अत्र भवति सवर्णदीर्घाख्यं सन्धिकार्यम् अत्र नैव भवति इत्यर्थः समीचीनं मित्राणि अदसोमात् इत्यत्र बहवः विशेषाः अग्रे वक्तव्याः वर्तन्ते भवन्तः अद्यतनपाठे यावान् अपि विचारः कृतः तं विचारं बुद्धौ स्थापयन्तु पुनः पुनः तत्र चिन्तनं कुर्वन्तु एतावान् विचारः सूत्रं सूत्रार्थः तस्य च एकम् उदाहरणम् अस्माभिः यत् पठितं तावन्तं विचारं बुद्धौ दृढीकुर्वन्तु इतः अग्रिमम् उदाहरणम् अग्रिमश्च सिद्धान्तः व्याख्यायाम् उक्ताः ये च सन्ति विशेषाः तान् विशेषान् वयम् अग्रिमे पाठे एव तत्र पठिष्यामः अद्यतनः पाठः अत्रैव सम्पन्नः भवति अतः वयं मङ्गलं कुर्मः मुनित्रयीन् नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः एवञ्च अत्सन्धिप्रकरणस्य एकषष्टितमः अथवा एकषष्टः पाठः अत्र सम्पन्नतां गतः।